श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ह्रींकारबोधितायै नमः. श्रीमद्देवी भागवत महापुराण மூலபாராயணம் ஸ்கந்தம் 3 அத்தியாயம் 30 ஸ்ரீராமச்சரிதம் 3வது பாகம். இத்துடன் 3வது ஸ்கந்தம் முடிவடைகின்றது. ஓம் நமச்சண்டிகாயை व्यासोवाच एवं तौ संविदं कृत्वा यावत् तूष्णीं बभूवतुः आजगाम तदाकाशान् नारदो भगवान् ऋषिः रणयन् महतीं वीणां स्वरग्राम विभूषितं गायन् बृहद्रथं साम तदा तमुपस्थितवान् दृष्ट्वा तं राम उत्थाय तदावत वृषं शुभम् आसनं चार्गपाद्यञ्च कृतवानमितद्युतिः पूजां परमिकां कृत्वा कृताञ्जलिरुपस्थितः उपविष्ट समीपे तु कृतज्ञो मुनिना हरिः. उपविष्टं तदा रामं सानुजं दुःखमानसं पप्रच्छ नारदप्रीत्या कुशलं मुनिसत्तमः कथं राघवशोकार्तो यथा वै प्राकृतो नरः हृतां सीतां च जानामि रावणेन दुरात्मना सूरसद्मकतश्चाहं श्रुतवान् जनकात्मजं पौलस्तेन हृतां मोहान् मरणं स्वमजानता तव जन्म चाकाकुत्थ पौलस्त्य निधनाय वै मैथिलीहरणं जातम् एतदर्थं नराधिप पूर्वजन्मनि वैदेही मुनिपुत्री तपस्विनी रावणेन वने दृष्टा तपस्यन्ती शुचिस्मिता प्रार्थिता रावणेनासो भव भार्येति राघव तिरस्कृतस्तयासौ जग्रा शशाप तत्क्षणं राम रावणं तापसे भृशं कुपिता त्यक्तुमिच्छन्ति देहं संस्पर्शदूषितं दुरात्मं नाशार्थं भविष्यामि धरातले अयो निजवरा नारी त्यक्त्वा देहं जहावपि सेयं रमांश सम्भूता गृहीता तेन रक्षसा विनाशार्थं कुलस्यैव व्याली त्रग्गिव सम्प्रमात् तव जन्म चकाकुत्थ तस्य नाशाय चामरैः प्रार्थितस्य हरेरंशाद्धज वंशेभ्य जन्मनः कुरु धैर्यं महाबाहो तत्र सा वर्तते वशा सती धर्मरता सीता त्वां ध्यायन्ति दिवानिशम् कामधेन पयपात्रे कृत्वा मघवता स्वयं पानार्थं प्रेषितं तस्याः पीतं चैवामृतं तथा सुरभिदुक्तपानात् सा क्षुद्रुद्दुःखविवर्जिता जाता कमलपत्राक्षी वर्तते वीक्षिता मया उपायं कथयाम्यद्य तस्य नाशाय राघव व्रतं कुरुष्व श्रद्धावान् अश्विने मासि साम्प्रतं नवरात्रोपवासं च भगवत्या प्रपोजनं सर्वसिद्धिकरं राम जपहोमविधानतः मेद्यैश्च पशुभिर्देव्या बलिं दत्त्वा विशंसितैः तशांशं हवनं कृत्वा शुषत्तकस्त्वं भविष्यसि विष्णुना सचरितं पूर्वं महा सुखिना राम कर्तव्यं नवरात्रव्रतं शुभं विशेषेण च कर्तव्यं पुंसा कष्टगतेन वै विश्वामित्रेण काकुत्स्थकृतमे तन्न संशयः प्रगुणाता वसिष्ठेन कश्यपेन तदैव च गुरुणा हृतधारेण कृतमे तन्महाव्रतं तस्मात् त्वं कुरु राजेन्द्र रावणस्य वधाय च इन्द्रेण वृत्रनाशाय कृतं व्रतमनुत्तमं त्रिपुरस्य विनाशाय शिवेनापि पुरा कृतं हरिणा मधुनाशाय कृतं मेरो महामते विधिवत् कुरु काकुत्स्थ व्रतमेतदन्धृतः श्रीरामोवाच का देवी किं प्रभावासा कृतो जाता किमवाह्वया व्रतं किं विधिवत् कारणं सर्वजन्तूनां ब्रह्मादीनां रघुत्वः तस्या शक्तिं विना कोऽपि स्पन्दितुं न क्षमो भवेत् विष्णुपालनशक्तिः सा कर्तृशक्तिः रुद्रस्य नाशशक्तिः सा त्वन्या शक्तिः पराशिवा यच्च किञ्चित् क्वचित् वस्तु सदसद्भुवनत्रये तस्य सर्वस्य या शक्तिः तदुत्पत्तिकृतो भवेत् न ब्रह्मा न यदा विष्णुः न रुद्रो न दिवाकरः न चेन्द्राद्या
सुरा सर्वे न तरा न धराधराः तथा सा प्रकृतिपूर्णा पुरुषेण परेण वै संयुता विहरत्येव युगादौ निर्गुणा शिवा सा भूत्वा सगुणा पश्चात् करोति भुवनत्रयम् तां ज्ञात्वा मुच्यते जन्तुः जन्म संसार बन्धनात् सा विद्या परमाज्ञेय वेदात्या वेदकारिणी असंख्यातानि नामानि तस्या ब्रह्मादिभिः किल गुणकर्मविधानैस्तु कल्पितानि च किं ब्रुवे अकारादिक्षकारान्तैः स्वरैर्वर्णैस्तु योजितैः असंख्येयानि नामानि भवन्ति रघुनन्दन श्रीरामोवाच विधिं मे ब्रूहि विप्रशे व्रतस्यास्य समासतः करोमि यद्यैव श्रद्धावान् श्रीदेव्या भूपूजनं तथा नारदोवाच पीठं कृत्वा समेताने संस्थाप्य जगदम्बिकाम् उपवासान् वै त्वं कुरु रामविधानतः आचार्योऽहं भविष्यामि कर्मण्यस्मिन् महीपते देवकार्यविधानार्थमुत्साहं प्रकरोम्यहं व्यासोवाच तच्छ्रुत्वा वचनं सत्यं मत्वा रामप्रतापवान् कारयित्वा शुभं पीठं स्थापयित्वाम्बिकां शिवां विधिवत् पूजनं तस्या चकार व्रतवान् हरिः सम्प्राप्ते साश्विने मासि तस्मिन् गिरिवरे तथा उपवासपरो रामः कृतवान् व्रतमुत्तमं होमं च विधिवत् तत्र बलिदानं च पूजनं प्रातरो चक्रतु प्रेम्णा व्रतं नारद सम्मतम् अष्टम्यां मध्यरात्रे तु देवी भगवती हि सा सिंहारूढा ददौ तत्र दर्शनं प्रतिपूजिता गिरिशृङ्गे स्थितो वाच मेघगम्भीरया चेदं भक्तिभावेन दोषिता देव्युवाच राम राम महाबाहो दुष्टां स्मत्यव्रतेन तेः प्रार्थयस्व वरं कामं यत्ते मनसि वर्तते नारायणां सशम्भूतस्त्वं वंशे मानवे नगे रावणस्य वधायैव प्रार्थितस्त्वमरैरसि पुरा मत्स्य धनं कृत्वा हत्वा घोरञ्च राक्षसं त्वया वै रक्षिता वेदासुराणामिदमिच्छता भूत्वा कच्छपरूपस्तु धृतवान् मन्दरं गिरिं अकूपारं प्रमत्तानां कृत्वा देवानभूषयः गोलरूपं परं कृत्वा दशनाग्रेण मेदिनीं धृतवानसि यद्राम भूत्वेन्द्रस्यानुजकामं देवकार्यप्रसादकः जमदग्निस्तुतस्त्वं मे विष्णोरंशेन सङ्गतः कृत्वान्तं क्षत्रियाणां तु दानं भूमेरदाद्विजे तदेदानीं तु काकुत्स्थजातो दशरथात्मजः प्रार्थितस्तु सुरैः सर्वैः रावणेनातिपीडितैः कपयस्तु सहाया वै देवांशा बलवत्तराः भविष्यन्ति नरव्याघ्रमच्चक्ति संयुता ह्यमी शेषांशोऽप्यनुदहजस्तेयं रावणात्मजनाशकः भविष्यति न सन्देहः कर्तव्योऽत्र त्वया नग वसन्ते सेवनं कार्यं त्वया तत्रातिश्रद्धया हत्वा च रावणं कृत्वा राज्यं रघुश्रेष्ठकन्दासि त्रिदिवं पुनः व्यासोवाच इत्युक्त्वान्तर्ददे देवी रामत्तु प्रीतमानसः समाप्य तद्व्रतं चक्रे प्रयाणं दशमी दिने विजया पूजनं कृत्वा दत्त्वा तानान्यनेकशः कपिपतिफलयुक्तसानुज श्रीपतिश्च प्रकटपरमशक्त्या प्रेरितपूर्णकामः उदधि तटगदोऽसौ सेतुबन्धं विधायाः यः नदमरश शत्रुं रावणं गीतकीर्तिः यशृणोति नरो भक्त्या देव्या चरितमुत्तमं स भुक्त्वा विपुलान् भोगान् प्राप्नोति परमं पदम् अन्त्यन्यानि पुराणानि विस्तराणि बहूनि च श्रीमद्भागवतस्यास्य न तुल्यानीति मे मतिः इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसाहस्र्यां संहितायां तृतीयस्कन्धे रामाय देवी वरदानं नाम 30ोऽध्यायः। ॐ श्रीजगदम्बार्पणमस्तु इति तृतीयस्कन्धः समाप्तः।